ॐ कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। ॐ नमो भगवते वासुदेवाय। अथ त्रयोदशोऽध्यायः। श्रीशुक उवाच निशम्य वाचं वदतो मुनेः पुण्यतमां नृप भूयः पप्रच्छ कौरव्यो वासुदेवकथाधृतः। विदुर उवाच स वै स्वायम्भुवः सम्राट् प्रियः पुत्रः स्वयम्भुवः प्रतिलभ्य प्रियां पत्नीं किं चकार ततो मुने। चरितं तस्य राजर्षे राधिराजस्य सत्तम ब्रूहि मे श्रद्धानाय विश्वक्सेनाश्रयो हि असौ श्रुतस्य पुंसां शुचिरः श्रमस्य नन्वञ्जसासूरिभिरीडितोऽर्थः यत्तत् गुणानुश्रवणं मुकुन्द पादारविन्दं हृदयेषु येषां। श्रीशुक उवाच इति ब्रुवाणं विदुरं विनीतं सहस्रशीर्षणश्चरणोपधानं प्रहृष्टरोमा भगवद्कथायां प्रणीयमानो मुनिरभ्यचष्ट। मैत्रेय उवाच यदा स्वभार्यया साकं जातः स्वायम्भुवो मनुः प्राञ्जलिः प्रणतश्चेदं वेदगर्भमभाषत। त्वमेकः सर्वभूतानां जन्मकृतवृत्तिदः पिता अथापि नः प्रजानां ते शुश्रूषा केन वा भवेत्। तद्विदेहि नमस्तुभ्यं कर्मसुड्यात्मशक्तिषु यत्कृत्वेह यशो विश्वगमुत्र च भवेद् गतिः। ब्रह्मोवाच प्रीतस्तुभ्यमहं तात स्वस्तिस्ताद्वां चितीश्वर यन्निर्व्यलीकेन हृदा साधिमित्यात्मनार्पितम् एतावत्यात्मजैर्वीर कार्या हि अपचितिर्गुरौ शक्त्या प्रमत्तिर्गृह्येत सादरं गतमत्सरैः। स त्वमस्यामपत्यानि सदृशान्यात्मनो गुणैः उत्पाद्य सा सधर्मेण गाम्यज्ञैः पुरुषं यज परं शुश्रूषणं मह्यं स्यात्प्रजारक्षया नृप। भगवांस्ते प्रजाभर्तुर्ऋषिकेशोऽनुतुष्यति येषां न तुष्टो भगवान् यज्ञलिङ्गो जनार्दनः तेषां श्रमो ह्यपार्थाय यदात्मानादृतः स्वयं। मनुरुवाच आदेशेऽहं भगवतो वर्तेयामि वसूदन स्थानं त्विहानुजानीहि प्रजानां मम च प्रभो। यदोकः सर्वसत्त्वानां महीमग्नामहाम्बसि अस्या उद्धरणे यत्नो देवदेव्या विधीयताम्। मैत्रेय उवाच परमेष्ठित्वपां मध्ये तथा सन्नामवेक्ष्यगां कथमेनां समुन्नेष्य इति दद्योधिया चिरं। सृजतो मे क्षितिर्वार्वे प्लाव्यमानारसां गता अथात्र किमनुष्ठेयमस्माभिः सर्गयोजितैः। यस्याहं हृदयादाशं स ईशो विददातु मे इत्यभिद्या यतो नासा
विवरात् सहसानगन् वराहतो को निरगाय दङ्गुष्टपरिमाणकः तस्याभिपश्यतः खस्तः क्षणेन किल भारत गजमात्रप्रवृद्धि तदद्भुतमभुन्महते मरीचि प्रमुखैर्विप्रैः कुमारैर्मनुना सह दृष्ट्वा तत्सौकरं रूपं तर्कयामास चित्रदा किमेतत्सौकरव्याजं सत्त्वं दिव्यमवस्थितम् अहोवताश्चर्यमिदं नासायामे विनिसृतं दृष्टोऽङ्गुष्ठशिरोमात्रः क्षणाद्गण्डशिलाशमः अपि स्विति भगवानेश यज्ञो मे खेदयन्मनः इति मीमांसतस्तस्य ब्रह्मणः ससूनुवे भगवान् यज्ञपुरुषो जगरजागेन्द्रसन्निभः ब्रह्माणं हर्षयामास हरिस्तांस द्विजोत्तमान् स्वगरजितेन ककुवः प्रतिश्वनयता विभुः निशम्यते गर्गरितं स्वखेद क्षयिष्णुमायामयशूकरस्य जनस्तपः सत्यनिवासिनस्ते त्रिभिः पवित्रैर्मुनयो गृह्णन् स्म तेषां शतं वेदवितानमूर्तिर्ब्रह्मावतार्यात्मगुणानुवादं विनद्य भूयो विबुधोदयाय गजेन्द्रलीलो जलमाविवेश उत्क्षिप्तवालः खचरः कठोरः सटाभिरुन्वन् खररोमसत्वक खुराहताभ्रसितदंष्ट्रैक्ष्य ज्योतिर्बभासे भगवान् महीद्रः घ्राणेन पृथिव्याः पदवीं विजिघ्रन् क्रोडापदेश स्वयमध्वराङ्गः करालदंष्ट्रोऽप्यकरालदृग्भ्या मुद्वीक्ष्य विप्रान् गृणतो विशतकम् सवज्रकूटाङ्गनिपातवेग विशीर्णकुक्षिस्तनयन्नुतन्वान् उत्सृष्टदीर्घोर्मिभुजैरिवार्तश्चुक्रोश यज्ञेश्वर पाहि मेति क्रूरैक्षुरप्रेरितरयंस्तदाप उत्पारपारं त्रिपरूरसायां ददर्श गां तत्र सुषुप्सुरग्रे यां जीवधानीं स्वयमभ्यदत्त स्वदंष्ट्रयोद्धृत्य महिं निमग्नां स उत्थितः सम्ररुचेरसायाः तत्रापि दैत्यं गदया पतन्तं शुनाभसन्दीपिततीव्रमन्यो जघानरुन्दानमसह्य विक्रमं सलील एवं मृगराडिवाम्भसि तद्रक्तपङ्काङ्कितगण्डतुण्डो यथा गजेन्द्रो जगतिं विविन्दन् तमालनीलं सितदन्तकोट्या क्ष्मामुत्क्षिपन्तं गजलीलयाङ्ग प्रज्ञाय बद्धाञ्जलयोनुवाकैर्विरिञ्चि मुख्या उपतस्तुरीशं ऋषयौचुः जितं जितं ते जितयज्ञभावन त्रयीं त्वं स्वां परिधुन्वते नमः यद्रूमगर्तेषु निलिल्युरध्वरास् तस्मै नमः कारणशूकरायते रूपं तवेतन्ननुदुष्कृतात्मनां दुर्दर्शनं देव यदध्वरात्मकं छन्दांसि यस्य त्वचि बर्हिरोम स्वाज्यं दृशि त्वं घृषु चातुर्होत्रं श्रुक्तुण्ड आसेत श्रुव ईशनाशयो ऋडोदरे चमसः कर्णरन्ध्रे प्राशित्रमास्ये ग्रसने ग्रास्तुते यत्सर्वणं ते भवन्नग्निहोत्रं दीक्षानुजन्मोपशतः शिरोधरं त्वं प्रायणीयो दयनीयदंष्ट्रः जिह्वाप्यवर्ग्यस्तव शीर्षकं क्रतोः सव्यावसत्यं चितयोऽसवोहिते सोमस्तुरेता सवनान्यवस्थितिः संस्था विवेदास्तव देवधातवः सत्राणि सर्वाणि शरीरसन्धिस् त्वं सर्वयज्ञक्रतुरिष्टिवन्दनः नमो नमस्तेऽखिलमन्त्रदेवता द्रव्याय सर्वकृतवे क्रियात्मने
वैराग्यभक्त्यात्मदयानुभावितै ज्ञानाय विद्या गुरवे नमो नमः। दंष्ट्राग्रकोट्या भगवंस्त्वया धृता विराजते भूधरभुः स भूधर यथा वनान्ये शरतोदता धृता मतङ्गजेन्द्रस्य सपत्रपद्मिनी त्रयीमयं रूपमिदं च सौकरं भूमण्डलेनाथ दत्ता धृतेन ते चकास्ति शृङ्गोटगणेन भूयसा कुलाचलेन्द्रस्य यथैव विभ्रमः संस्थापयैनां जगतं शतस्थुषां लोकाय पत्नीमसि मातरं पिता विधेम चास्यै नमसा सह त्वया यस्यां स्वतेजोऽग्निनिवारणावदाः कश्रद्धतीतान्यतमस्तव प्रभो रसां गताया भुव उद्विवर्हणं न विस्मयोऽसौ त्वयि विश्वविस्मये यो माययेदं ससृजेति विस्मयं विधुन्वता वेदमयं निजं वपुर्जनस्तपः सत्यनिवासिनो वयं शठाशिखोद्धूतशिवाम्बुबिन्दुभिर्विमृज्यमाना वृषमीशपाविताः सवैवता भ्रष्टमतिस्तवैषते यः कर्मणां पारमपारकर्मणः यद्योगमाया गुणयोगमोहितं विश्वं समस्तं भगवन्विदेशं मैत्रेय उवाच इत्युपस्थीयमानस्तैर्मुनिभिर्ब्रह्मवादिभिः सलिलेशपुराक्रान्त उपाधत्तावितावनिं सैत्थं भगवानूर्विं विश्वक्सेनः प्रजापतिः रसाया लीलयोन्नीता मप्सून्यस्य ययौ हरिः य एवमेतां हरिमेधसो हरेः कथां सुभद्रां कथनीयमायिनः शृण्वेत भक्त्या श्रवयेत वो सतीं जनार्दनोऽस्यासुहृदि प्रसीदति तस्मिन् प्रसन्ने सकलाशिषां प्रभौ किं दुर्लभं ता विरलं लवात्मभिः अनन्यदृष्ट्या भजतां गुहाशयः स्वयं विदत्ते स्वगतिं परः परां को नामलोके पुरुषार्थसारवित् पुरा कथानां भगवत्कथासुधाम् आपेयकर्णाञ्जलिभिर्भवापः महो विरज्येत विना नरेतरम्। ओम जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे वराह प्रादुर्भावानुवर्णने त्रयोदशोऽध्यायः।